शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानामेकदन्तमुपास्महे। दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिमयीमक्षमालां दधाना हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। नमस्कार. We will start Namaskaram. today also. So I was thinking maybe tomorrow we can read new shlokas. Today also we will do Parayana. So if one of you is ready, you can start from 35. We will start from 35 because we have already completed 67 shlokas, I think. Right? I think we stopped at 67. So Correct, we'll correct. start from 67. 35 so that we get more accustomed to the later shlokas because we have done Parayana of the earlier shlokas many, many times. Hmm. Arpanaji, you want to do or should I start? You can start. Actually, I'm waiting for. I have to record at class, so I'm just waiting for to start that recording. Okay. Recording start कर दिया है मैम. नहीं ये I'm TA of the course, ML course. अच्छा. Okay, all right. Waiting for professor to come and then start. Okay. Yeah. Okay, then sir, I will start. Yes. त्वमेव राजा धर्मज्ञ इति रामं वचोब्रवीत् रामोऽपि परमोधारः सुमुखः सुमहायशाः सुमहायशाः. Nice. Right? Yes, sir. Nice. Correct? Correct. न चैच्छत् पितुरादेशात् राज्यं रामो महाबलः पादुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः विवर्तयामास ततो भरतं भरताग्रजः सकामम् अनवाप्यैव सकामम् अनवाप्यैव रामापादा उपस्पृशन् रामपादा उपस्पृशन् नन्दिग्रामे करोद्राज्यं रामागमनकाङ्क्षया गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेकाग्रो दण्डकान् प्रविवेशः प्रविश्यतु महारण्यं रामो राजीवलोचनः विरातं राक्षसं हत्वा शरभङ्गं ददर्शः
सुतीक्ष्णं च अपि अगस्त्यभ्रातरं तथा सुतीक्ष्णं तीक्ष्णं चाप्यगस्त्यं च अगस्त्यभ्रातरं तथा सुतीक्ष्णं चाप्यगस्त्यं चाप्यगस्त्यं च चाप्यगस्त्यं च अगस्त्यभ्रातरं तथा. ओके. सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्यभ्रातरं तथा अगस्त्यवचनाच्चैव जघ्राहैन्ध्रं शरासनम् खड्गं च परमप्रीतः तूणी चाक्षयसायकौ वसतस्तस्य रामस्य वने वनचरैः सह. So you have to break it here, sir. Vane vanacharaiः सह वसतस्तस्य रामस्य वने वनचरैः सह ऋषयो भाग्यमन् सर्वे वधयासुररक्षसान् सुतेषां प्रतिशुश्राव राक्षसानां तथा वने. Yes, sir. प्रतिज्ञातश्च रामेण वधः संयति रक्षसान् ऋषीणामग्निकल्पानां दण्डकारण्यवासिनाम् Okay. तेन तत्रैव वसथा जनस्थानि निवासिनी निरूपितशूर्पणखा राक्षसी कामरूपिणी ततः शूर्पणखावख्यात् उद्युक्तान् सर्वराक्षसान् करं त्रिशिरसं चैव दूषणं चैव राक्षसम् निजघान रणे रामः तेषां चैव पदानुगान् वने वस्मिन्नि वसथा जनस्थान निवासिनाम् रक्षसां निहतान्यासन् सहस्राणि चतुर्दश ततो ज्ञातिवदं श्रुत्वा रावणः क्रोधमूर्छितः सहायं वरयामास मारीचं नाम राक्षसं वार्यमाणः सुबुहुशो मारीचेन स रावणः न विरोधो बलवता. Sir, your sharing is stuck, I think. Hello? Can you guys hear me? Yeah, I think it's stuck. Okay. You have a local copy, no? Yeah. I will continue to read. Sure. Navirodho bhalavata क्षमो रावण तेन थे अनाधृत्यथु तद्वाक्यं रावणः कालचोदितः जगाम सह मारीचः तस्याश्रमपदं तदा तेन मायाविना दूरम् अपवाह्य नृपात्मजौ जहार्य भार्यां रामस्य क्रुद्धम् अत्वा जटायुषं क्रुद्धं च निहतं दृष्ट्वा हृतां श्रुत्वा च मैथिलीं राघवः
शोक संतृप्तो शोक santapto. राघव Sorry, sir. शोक संतप्तो. I had to quickly take a call, so I had to go home. Yeah, no Yeah, problem. I got a call from my advisor, so No please. problem, sir. I'm sorry. No, no. राघव शोक संतप्तो विललाप कुलेन्द्रियः विनलापाकुलेन्द्रियः विललापाकुलेन्द्रिय नैव शोकेन रुद्रं दग्ध्वा जटायुषम् रन्दग्ध्वा जटायुषम् मार्गमाणो वने सीतां राक्षसं सन्ददर्शः कबन्धन् नाम रूपेण विकृतं घोरदर्शनम्. Yes. So I would like to, as you are getting more and more familiar with the shlokas, try to sing as well, slowly. Yeah. Still some pronunciation I'm struggling. I practice. Yes, And yeah, raga I slowly. have not got it at No, all. not today. Slowly. Eventually. Yeah, yes, that's the goal. In your teaching. Margamano vane sitam rakshasam sandadharshaha kapandham. Sandadarshaha. Sir, dadarshaha. Dadha iti na. Dadarshaha. Sandadharshaha. Sandadharshaha. Kapandham nama rupena vikrutam ghora darshanam tam nihatya mahabhavut babhur dadhaha swargatascha saha sachasya kathayamasa shabarim dharmacharinim. You can stop here, sir. Shamani. We'll give chance to Arpana ji. Sure. Can you read Thank now? Yes. Okay. Yes. श्रीमणि धर्म निपुणा श्रमणीं धर्मनिपुणाम् अभिगच्छेति राघवम्. श्रमणीं श्रीमणिं धर्म निपुणा अभ्यगच्छेति राघवम् अभिगच्छेति Okay, I will say again. Yes. श्रमणीं धर्म निपुणाम् अभिगच्छेति राघवम्. अभिगच्छेति राघवम्. Abhigaccha. Hey Rama, Abhigaccha. Go to her. अभिगच्छेति राघवम्. Abhigaccha. Okay, cha will all. Abhigaccheti raghavam. Abhigaccheti raghavam. So, 1 minute. So the point is, the word there is, just a second. Because of this long sandhis, it is hard for us to follow sometimes. So, what is being said is, Dharmanipunam Abhigaccha iti. So, what is being said? What they are trying to say is this. Dharmanipunam. So, at the end there is Dharmanipunam. Right? And then this is followed by Abhigaccha. Abhi is an upasarga, it is the prefix, and the verb is gaccha. Gaccha is the form of saying, you go. Jao. The word jao is gaccha in Sanskrit. So it is actually telling somebody to do something. Yeah, aham gacchami is there, no? Gacchami मतलब मैं जाऊंगा, नहीं तो जाऊंगी. लेकिन गच्छा मतलब जाओ, तुम जाओ. In fact, अभिगच्छा मतलब उसके पास जाओ. अभिगच्छा उसके बाद इति है. इति. Okay. So now what is happening? Dharmanipunam a. This a and ma add together to form ma.
in the middle. Dharmanipunamabhigaccha abhigaccha iti. So gaccha iti, you can again split this into three. There is the ch, half ch, and then there is the ch, and then that is followed by a. So cha contains three. Ch, ch, a. This is cha, and this I is being followed by e. So because of these two, what will happen? A will come. When these two add, you get A. Okay. जब ये तीनों ऐड हो जाएंगी तो क्या होगा? 6 हो जाएगा. ती वो ऐसे ही आ रहा है. अभिगच्छेति राघवम् श्रमणीं धर्मणि निपुणामभिगच्छेति राघवम्. शर्मणिं धर्मनिपुणाम् अभिगच्छेति राघवम्. बस इतना ही. सोऽभ्यगच्छन् महातेजाः सोऽभ्यगच्छन् महातेजः शबरीं तेजाः शबरीं शत्रुसूदनः शबरीं शत्रुसूदनः शबर्या पूजितः सम्यक् शबर्या पूजितः सम्यक् रामो पूजितः सम्यक् शबर्या पूजितः सम्यक् रामो दशरथात्मजः. पंपातीरे हनुमता संगतो वानरेणः हनुमद्वचना चैव सुग्रीवेण समागतः. सुग्रीवाय च तत्सर्वं शंसाद् रामो महाबलः. संसद रामो महाबलः. अदितः न आदितः तद् यथावृत्तं सीतायाश्च विशेषतः आदितः तद् यथावृत्तं सीतायाश्च विशेषतः दोनों के बीच में आपको डिफरेंस दिखना चाहिए. हाँ जी. शाह और शाह के बीच में आपको सुनाई देना होगा दोनों फर्क क्या है दोनों. सीतायाश्च विशेषतः. सीतायाश्च याश्च मत बोलिए. याश्च विशेषतः. सीतायाश्च विशेषतः. सुग्रीवश्चापि तत्सर्वं श्रुत्वा रामस्य वानरः चकार सख्यं रामेण प्रीतश्चैवाग्निसाक्षिकम्. ततो वानरराजेन वैरानुकथनं प्रति रामाया वेदितं सर्वं प्रणया दुःखीन तेन च. प्रणयात् दुःखितेन च.
pranayat dukhitena cha. That So actually person here, is not this is happy. what I learned recently. Normally we said dukkha, but that is slightly incorrect. The visarga is there, right? We need to Yeah, pronounce the visarga also. You are directly saying dukkha. Dukkha is it's not correct. It is yeah. rather dukkha. Dukkha. Dukh, Dukh. dukh, Dukkha. dukha, Ha, dukha, ha. dukha. Okay. Pranaya dukhitena cha. Pranaya dukhitena cha. हाँ जी. Okay. Ramaya veditam sarvam pranaya dukhitena cha. Okay. I think this, practice Yeah. I was thinking. You got it previous time, but yeah. प्रतिज्ञानितं च रामेण प्रतिज्ञातं च रामेण. प्रतिज्ञानितं च रामेण ज्ञान इति नास्ति. ज्ञातं. प्रतिज्ञातं च रामेण. प्रतिज्ञा प्रतिज्ञा कृतवान्. ज्ञातं हम्म, प्रतिज्ञातं च रामेण हम्म. तदा बालीवधं प्रति I think this is where we वालिंश्च stop. Oh, no. huh? Okay, continue. no वालिंश्च बलं तत्र कथयामास वानरः वालिनश्च बलं तत्र कथयामास वानरः. वालिनश्च बलं तत्र कथयामास वानरः. अब इसको आधा कर रही हो, इसको भी आधा कर रही हो. ओके वालिनश्च वालिनश्च बलं तत्र कथयामास वानरः. वालिनश्च बलं तत्र कथयामास वानरः. ठीक है. सुग्रीवः शङ्कितश्चास्मि नित्यं वीर्येण राघवे. सुग्रीवः शङ्कितश्चासीत् नित्यं वीर्येण राघवे. सुग्रीवः शङ्कितश्चासीत् शङ्कितश्चासीत्. शङ्कितश्चासीत् नित्यं वीर्येण राघवे. हम्म. राघव प्रत्यायार्थं तु राघव प्रत्ययार्थं प्रत्ययार्थं तु. तु राघव प्रत्ययार्थं तु राघव प्रत्ययार्थं तु. राघव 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 राघवप् न ओके राघव प्रत्ययार्थं तु. ओके राघव प्रत्ययार्थं तु दुन्दुभे कामयुत्तमं कायमुत्तमम्. काय उत्तमं कायम् उत्तमम्. काय कायम् ओके उत्तमम्. कायमुत्तमम्. कायम् उत्तमं कायमुत्तमम्. कायमुत्तमं राघव राघव प्रत्ययार्थं तु दुन्देभे कायमुत्तमं दुन्दुभेः कायमुत्तमम्. दुन्दुभे कायमुत्तमं. आ गया? नहीं. दुन्दुभेः कायमुत्तमम्. दर्शयामास सुग्रीवो महापर्वतसन्निभं महापर्वतसन्निभम्. महापर्वतसन्निभं show me this completely. Oh, sir. उत्स्मयित्वा महाबाहुः. उत्समयित्वा महाबाहुः उत्स्मयित्वा. उत्स्मयित्वा उत्स्मयित्वा महाबाहुः प्रेक्ष्य चास्ति महाबलः.
प्रेक्ष्य चास्थि महाबलः प्रेक्ष्य चास्थि महाबलः प्रेक्ष्य चास्ति महाबलः चास्थि प्रेक्ष्य चास्ति महाबलः अस्थि अस्थि मतलब समझते हो ना आप स्केलेटन हाँ प्रेक्ष्य he saw प्रेक्ष्य means he saw who महाबाहुः who is महाबाहुः महाबलः रामः इति उत्स्मयित्वा means he mildly smiled looking at that body of Dundubhi Mahaparvata Sannibham. So the skeleton, the remains of this Kabandha Rakshasa who was killed by Vali, right? Yes. So what is happening if you remember the story back? Yeah. Sugriva does not yet trust Rama's power. He does not believe that Rama is actually that strong. And then in order to see how strong Rama is, he starts telling how Balavan this Vali is. Valinascha balam tatra kathayamasa vanaraha. Valinaha balam kathayamasa. He started telling about how powerful Vali is. Sugrivaha shankitaschaasit nityam viryena raghave. So he was always shankitaha. He was always doubtful. Raghava pratyayarthantu. In order to determine if Rama is that powerful, Dundubhehe kayamuttamam darshayamasa. He started showing. Darshayamasa means he started showing the body or the remains of Dundubhi. Okay. How was it? Mahaparvata Sannibham. It was like a huge mountain. Utsmayitva Mahabahuः प्रेक्ष्य चास्थि महाबलः महाबाहुः महाबलः रामः Utsmayitva. First he smiled looking at the body. Prekshya Asthi, looking at the skeleton, he smiled. Padangusthena chikshepa. Pada angusthena, with the toe, big toe of the foot. Chikshepa, he threw or kicked. Sampurnam dashayojanam. So the body was Sampurnam dashayojanam chikshepa. So the body, after he kicked it, chikshepa, meaning he kicked it, what happened to the body? It flew 10 yojanas. 10 yojanas. Each yojana is like 12 kilometers, approximately. Or 12 miles, I think. Let's see. Let's quickly search. Kilometers. Around 8 to 16. So let's take an average of 12. Okay. So 12. So 120 kilometers. So it's like Here he to kicked in Mysore. Bengaluru, it fell in Mysore. Yeah. Mysore is 120 kilometers, huh? Yeah. So. Around, yeah. Padangusthena chikshepa sampurnam dashayojanam. पादानुगुष्ठेन चिक्षेप Padangusthena. पादाङ्क्षेप सम्पूर्णं दशयोजनं बिभेद च पुनः सालान् सप्तैकेन महेशुना गिरिं रसातलं चैव जनयन् प्रत्ययं तदा गिरिं रसातलं चैव जनयन् प्रत्ययं. Okay, can you say it? I'm confused. I'm getting confused. Pratyayam tada. Pratyayan tada. Pratyayan. Janayena. Janayan pratyayam tada. Janayan pratyayam tada. Tata. Okay, it will be tataf, na? I have not
Okay. Oh, Tatah Pritamanasteena Vishwastah Samahakapihi. This is done actually. We did it. yeah. Tatah Preet Manastena Viswastassa Mahakapihi. विश्वस्तः उसको विश्वास हो गया. Yes. ततः मतलब तब किष्किन्धाम प्रीतमानास. Okay, please read. किष्किन्धाम राम सहितो जगाम च गुहाम तदा. Yeah, we did it till here. Yes. Okay, we still have time. I think today somebody new has come. Namaste, Srinivas ji. Hello. Srinivas ji, are you there? Okay, you might be busy. Mahesh ji, would you like to read again? Continue. Oh, okay. Srinivas ji. Can you hear me? We are unable to hear you. Okay, unfortunately, I think there is some mic problem. We are unable to hear you. You can. Sorry. I was on mute. I couldn't. I was speaking. Sorry. Oh, okay, no problem. Would you like to continue, sir? I think Oh, where did you yes. stop? You stopped around 45 or 46. I think this is where we stopped with you. You stopped here, if I remember correctly. Tena tatraiva. Yes. Okay. Yeah, I will continue from Tena tatraiva. Okay. Tena tatraiva vasatha janasthani nivasini. Janasthana nivasini. Okay. Janasthana nivasini. Virupita Shurpanakha Kamarupini Tatha Shurpanakha Kyath Shurpanakha Vyakyat Tatha Shurpanakha Vakyat Udyuktan Sarva Rakshasan Karam Trishirasam Chaiva Karam Trishirasam Chaiva Karam Trishirasam Chaiva Dushanam Chaiva Rakshasam Nijaghana Rane Ramaha Tesham Chaiva Padanughan Vane tasminni vasatha janasthana nivasinam. Janasthana nivasinam. Rakshasam nihatanyasan sahasrani chaturdasha Sahasrani Chaturdasha. Sahasrani, sir. Sahasrani. So, Srani is there. Yes, sir. Rakshasam. Sahasra means 1,000, right? Sahasrani Chaturdasha. 14,000. Chaturdasha means 14. Yes, sir. Please continue. Rakshasam nihatanyasan sahasrani chaturdasha tato jnati vadham shrutva ravana krodha murchitaha sahayam varayamasa maricham nama rakshasam varyama. Normally, it will be easier if you say Marichan Nama Rakshasam. Marichan. So you make this Sunna into Na. Okay, Marichan Nama. It is easier. Like that is the Sandhi. When the Sandhi happens, that is what it will become. Okay. Marichan Nama Rakshasam. Yes. Marichan Nama Rakshasam.
Okay. Sahayam varayamasa Marichan rakshasam Varyamanas subahusho Marichena sa Ravanaha Navirodho bhalavata Shamo Ravanatena te Anadrutya tu tadvakyam Ravana kala choditaha Jagama saha marichaha Tasyashrama padam tada Tena maya vina dhuram Apavahya nrupatmajau Jahara bhadyam ramasya Rudram atva jatayusham Rudram cha nihatam drushtva Rutam shrutva cha maithilim Raghavak shoka santaptho Vilalapa kulaendriyaha Vilalapakulendriyaha. Vilalapa kulendriyaha Tataste naiva shokena Rudram dagdva jatayusham Margamano vane Sitam rakshasam sandadharshaha Kabandham nama rupena Vikrutam ghora darshanam Tam nihatya mahabhahur dadaha swargatascha saha Sachasya katayamasa Shabarim dharmacharinim Shamanim dharma nipunam Abhigacheti ragavam Sobhya gachman mahatejaha Shabarim shatrusudhanaha Jabarya pujitas samyak Ramo dasharathatmajaha Pampatire hanumata Sangato vanarenaha Hanumadvachanachaiva Sugrivena samagataha Sugrivaya cha tatsarvam Shamsadramo mahabalaha Aditastad tadaya ruttam Tastad yatha vrittam. Aditastadya tadhyata ruttam tad yatha Tha yatha. yatha Aditaha tat yatha vrittam. Aditastad yatha vrittam. Aditas Tat yesterday you explained this split, but still yes. I missed Aditaha tat Aditas Aditas tad yatha yatha vrittam. That's all. ruttam. You got it, sir. Aditastad yatha ruttam Yascha visheshataha Sugrivaschapi tat sarvam Shrudva ramasya vanaraha Chakara sakyam ramena Pritaschaivaagni sakshikam Tato vanara rajena Vairanu kathanam prati Ramaya veditam sarvam pranayadhukhithena cha pratignatam cha ramena tada vali vadham prati vali nascha balam tatra kathayamasa vanaraha
सुग्रीवः शङ्किताश्चासीन् शङ्कितश्चासीत् सुग्रीवः शङ्किताश्चासीत् नित्यं वीर्येण राघवे नित्यं वीर्येण राघवे नित्यं वीर्येण राघवे नित्यं वीर्येण राघवे सुग्रीवः शङ्किताश्चासीत् शङ्कितश्चासीत् चासीत् ओके सुग्रीवः शङ्किताश्चासीत् सुग्रीवः शङ्किताश्चासीत् नित्यं वीर्येण राघवे राघव प्रत्ययार्थं तु दुन्दुभे कायमुत्तमम् दुन्दुभेः कायमुत्तमम् दर्शयामास सुग्रीवो महापर्वतसन्निभम् उत्स्मयित्वा महाबाहुः प्रेक्ष्य चास्ति महाबलः पादाङ्गुष्ठेन चिक्षेप सम्पूर्णं दशयोजनम् बिभेद च sir. Very nice, sir. Very nice. I am loving your singing. बिभेद च पुनः सालान् बिभेद च पुनः सालान् सप्तैकेन महेशुना गिरिं रसातलं चैव जनयत् प्रत्ययं तदा ततः प्रीतमनास्तेन विश्वस्तः स महाकपिः विश्वस्तः स महाकपिः किष्किन्धां राम सहितो जगाम च गुहां तथा. I think we stopped here. Nice, very nice. Let's see if we can read all of them in 10 minutes from the start. Okay. Om tapasvadhyaya niratam tapasvi vagvidamvaram naradam paripapracha valmikir munipungavam konvasmin sampratam loke gunavan kascha viryavan dharmajnascha kratajnascha satyavakyo drudhavratah charitrena cha koyuktah सर्वभूतेषु कोहितः विद्वान् कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् को जितक्रोधो द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधन्नरम् श्रुत्वा चैतत्त्रिलोकज्ञो वाल्मीकिर्नारदो वचः श्रूयतामिति चामन्त्र्य प्रहृष्टो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतान्नरः इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहुः कम्बुग्रीवो महाहनुः महोरस्को महेश्वासो गूढजत्रुडनिन्दमः आजानुबाहुः सुशिराः सुललाटः सुविक्रमः समः समविभक्ताङ्गः स्निग्धवर्णः प्रतापवान् पीनवक्षा विशालाक्षो लक्ष्मीवान् शुभलक्षणः धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः शुचिर्वश्यः समाधिमान् प्रजापतिसमश्रीमान् धाता रिपुनिषूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुः अधीनात्मा विचक्षणः
सर्वदाभिगतः सद्भिः समुद्र इव सिन्धुभिः आर्यः सर्वसमश्चैव सदैव प्रियदर्शनः स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये धैर्येण हिमवानिव विष्णुना सदृशो वीर्ये सोमवत् प्रियदर्शनः कालाग्निसदृशः क्रोधे क्षमया पृथिवी समः धनदेन समस्त्यागे सत्ये धर्म इवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथः सुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया यौवराज्येन संयोक्तुम् ऐच्छत् प्रीत्या महीपतिः तस्याभिषेकसम्भारान् दृष्ट्वा भार्याथ कैकयी पूर्वं दत्तवरा देवी वरमेन मयाचत विवासनं च रामस्य भरतस्याभिषेचनं स सत्यवचनाद् राजा धर्मपाशेन संयतः विवासयामास सुतं रामं दशरथः प्रियं स जगाम वनं वीरः प्रतिज्ञामनुपालयन् पितुर्वचननिर्देशात् कैकेय्याः प्रियकारणात् तं व्रजन्तं प्रियो भ्राता लक्ष्मणोऽनुजगामः स्नेहात् विनयसम्पन्नः सुमित्रानन्दवर्धनः भ्रातरं दयितो भ्रातुः सौभ्रात्रमनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमा वधूः सीताप्यनुगता रामं शशिनं रोहिणी यथा पौरैरनुगतो दूरं पित्रा दशरथेन च शृङ्गिबेरपुरे सूतं गङ्गाकूले व्यसर्जयत् गुहमासाद्य धर्मात्मा निषादाधिपतिं प्रियम् गुहेन सहितो रामो लक्ष्मणेन च सीतया ते वनेन वनं गत्वा नदीस्तीर्त्वा बहूदकाः चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसथं कृत्वा रममाणा वने त्रयः देवगन्धर्वसङ्काशास्तत्र ते न्यवसन् सुखम् चित्रकूटं गते रामे पुत्रशोकातुरस्तथा राजा दशरथः स्वर्गं जगाम विलपन् सुतम् ऋते तु तस्मिन् भरतो वसिष्ठप्रमुखैर्द्विजैः नियुज्यमानो राज्याय नैच्छत् राज्यं महाबलः स जगाम वनं वीरो रामपादप्रसादकः गत्वा तु सुमहात्मानं रामं सत्यपराक्रमम् अयाचत् भ्रातरं रामम् आर्यभावपुरस्कृतः त्वमेव राजा धर्मज्ञ इति रामं वचोब्रवीत् रामोऽपि परमोदारः सुमुखः सुमहायशाः न चैच्छत् पितुरादेशाद् राज्यं रामो महाबलः पादुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः निवर्तयामास ततो भरतं भरताग्रजः स काममनवाप्यैव रामपादावुपस्पृशन् नन्दिग्रामे करोद्राज्यं रामागमनकाङ्क्षया गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेकाग्रो दण्डकान् प्रविवेशः प्रविश्यतु महारण्यं रामो राजीवलोचनः विराधं राक्षसं हत्वा शरभङ्गं ददर्शः सुदीक्ष्णं चाप्यगस्त्यं च अगस्त्यभ्रातरं तथा अगस्त्यवचनाच्चैव जग्राह इन्द्रं शरासनम् खड्गं च परमप्रीतस्तूणी चाक्षयसायकौ वसतस्तस्य रामस्य वने वनचरैः सह ऋषयोऽभ्यागमन् सर्वे वधायासुररक्षसां स तेषां प्रतिशुश्राव राक्षसानां तथा वने प्रतिज्ञातश्च रामेण वधः संयतिरक्षसां ऋषीणाम् अग्निकल्पानां दण्डकारण्यवासिनां तेन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी तः शूर्पणखा वाक्यात् उद्युक्तान् सर्वराक्षसान् खरं त्रिशिरसं चैव दूषणं चैव राक्षसं निजघानरणे रामस्तेषां चैव पदानुगान् वने तस्मिन् निवसता जनस्थाननिवासिनां राक्षसां निहतान् न्यासन् सहस्राणि चतुर्दश ततो ज्ञातिवधं श्रुत्वा रावणः क्रोधमूर्च्छितः सहायं वरयामास मारीचन्नाम राक्षसम् वार्यमाणः सुबहुशो मारीचेन स रावणः न विरोधो बलवता क्षमो रावणतेन ते अनादृत्य तु तद्वाक्यं रावणः कालचोदितः जगाम सह मारीचः तस्याश्रमपदं तदा
तेन मायाविना दूरम् अपवाह्य नृपात्मजौ जहार भार्याम् रामस्य क्रुद्धम् हत्वा जटायुषम् क्रुद्धम् च निहतम् दृष्ट्वा हृतम् श्रुत्वा च मैथिलीम् राघवः शोकसन्तप्तो विललापाकुलेन्द्रियः ततस्तेनैव शोकेन क्रुद्धम् दग्ध्वा जटायुषम् मार्गमाणो वने सीताम् राक्षसम् सन्दर्दर्शः कबन्धन् नाम रूपेण विकृतम् घोरदर्शनम् तम् निहत्य महाबाहुः ददाह स्वर्गतश्च सः स चास्य कथयामास शबरीम् धर्मचारिणीम् श्रमणीम् धर्मनिपुणाम् अभिगच्छेति राघवम् सोऽभ्यगच्छन् महातेजाः शबरीम् शत्रुसूदनः शबर्या पूजितः सम्यक् रामो दशरथात्मजः पम्पातीरे हनुमता सङ्गतो वानरेणः हनुमद्वचनाच्चैव सुग्रीवेण समागतः सुग्रीवाय च तत्सर्वम् शंसत् रामो महाबलः यथावृत्तम् सीतायाश्च विशेषतः सुग्रीवश्चापि तत्सर्वम् श्रुत्वा रामस्य वानरः चकार सख्यम् रामेण प्रीतश्चैवाग्निसाक्षिकम् ततो वानरराजेन वैरानुकथनम् प्रति रामायावेदितम् सर्वम् प्रणयाद्दुःखितेन च प्रतिज्ञातम् च रामेण तदा वालिवधम् प्रति वालिनश्च बलम् तत्र कथयामास वानरः सुग्रीवः शङ्कितश्चासीत् नित्यम् वीर्येण राघव प्रत्ययार्थम् तु दुन्दुभेः कायमुत्तमम् पुनः राघव प्रत्ययार्थम् तु दुन्दुभेः कायमुत्तमम् दर्शयामास सुग्रीवो महापर्वतसन्निभम् उत्स्मयित्वा महाबाहुः प्रेक्ष्य चास्थि महाबलः पादाङ्गुष्ठेन चिक्षेप सम्पूर्णम् 10 योजनम् बिभेद च पुनः सालान् सप्तैकेन महेशुना गिरिम् रसातलम् चैव जनयन् प्रत्ययम् तदा ततः प्रीतमनास्तेन विश्वस्तः स महाकपिः किष्किन्धाम् रामसहितो जगाम च गुहाम् तदा इति एतत् पर्यन्तं वयं पठितवन्तः. So it took 10 minutes. Correctly 10 minutes. This is a very high target for us. Slowly one day. It's not like I was born knowing Ramayana. Looks like. Definitely not. I only learned it like, in fact, let me tell you a secret. I don't know if I should tell this. I did Kanthasthikarana of these shlokas last year, only up to around 50th shloka. And from the 50, okay. I am reading these for the first time, just like you all. Wow. But yeah, your grammar and other language skills play a huge role. That is true. Having some background and understanding Sanskritam, knowing where to break these words and how to pronounce them, that will definitely help, sir. Yes, that is there. That is there. We'll stop the recording and then we can continue talking. Okay. Sir, one question I had, which